जय शंकर की मित्रों। तो आइए आज हम श्री शिव महिम्न स्तोत्र का पाठ करेंगे। यह स्तोत्र भगवान शिव को अत्यंत प्रिय है। यह गंधर्व राज पुष्पदंत द्वारा रचित है और इस स्तोत्र के पाठ से भगवान शंकर अत्यंत प्रसन्न हो जाते हैं, इसलिए इसका नित्य पाठ करना चाहिए। आइए शुरू करते हैं। पुष्पदन्तौवाच महिम्नः पारं ते परमविदुषो यद्यसदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्यः सर्व स्वमतिपरिणामावधिगृह्णन् ममापेशः स्तोत्रे हरनिरपवादः परिकर अतीतः पन्थानं तव च महिमा वाङ्मनसयोरतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीतावाचः परममृतं निर्मितवतस्तव ब्रह्मन् किं वा गपिसुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्यवसिता तवैश्वर्यं यत्तज्जगद उदयरक्षाप्रलयकृत् त्रयीवस्तु व्यस्तं त्रिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयमरमणिं विहन्तुं व्याक्रोशिं विदधत इहैके जडधियः किमिह किं काय स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्कैश्वर्ये त्वयि यनवसरधुस्थोऽथ धियः कुतर्कोऽयं कांश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोका किमवयववन्तोऽपि जगता अधिष्ठातारं किं भवविधिर्नाधृत्य भवति अनीशो वा कुर्याद्भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवर संशेदत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्या दृजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमेव
त्वमसि पयसा मर्णव इव महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिना कपालं चेति यत् तव वरदतन्त्रोपकरणं सुरास्तां तां रिद्धिं दधति च भवद् भूप्रणिहितां न हि स्वात्मारामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो ध्रुव्याध्रुवे जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जिर्हेमि त्वां न खलु ननु धृष्टा मुखरता तवैश्वर्यं यत्नाद्यदुपरि विरिञ्चो हरिरधः परिच्छेतुं याता वनलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणाद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किन्मनोवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहु न भृतरणकण्डूपरवशान् शिरः पद्मः श्रेणी रचितचरणां भोरुहवले स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्जितमिदम् अमोष्यत्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्यापाताले प्यालसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यद्रिद्धिं सूत्राम्णो वरद परमोच्चैरपि सति मधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोर्न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनति अकाण्डः ब्रह्माण्डः क्षयचकितदेवासुरकृपा विधेयस्यासिध्यस्त्रिनयनविषं संहृतवतः सकल्माषः कण्ठे तव न कुरुते नाश्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानैव
क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखा सपश्यन्निषत्वा मितरसुरसा धारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशिषुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदं पदं विष्णुर्भ्राम्यद् भुजपरिगरो गणग्रहगणं मुहुर्द्यौर्द्यौः स्थम्यात् यनिभृतजटा ताडिततटा जगद्रक्षायै त्वं नटसि ननु वा मयैव विभूता वियद्व्यापितारा गणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृषतलघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमित् यनेनैवोन्नयं धृतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शर इति तिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिर्विधेयैः क्रीडन्त्यो न खलु परतन्त्रः प्रभुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोर्यदेकोनेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहरजागर्ति जगताम् क्रतौ सुप्ते जाग्रत् त्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानः प्रतिभुवं श्रुतो श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृता वृषीणां मार्त्विज्यं शरणदसदस्यः सुरगणाः क्रतुभेषस्त्वत्तः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तुः श्रद्धा विधुरमभिचाराय हिमखा प्रजानाथं नाथः प्रसभमभिकं स्वां दुहितरं गतं रोहिद्भूतां रीरमैषु मृषस्य वपुषा धनुष्पाणिर्यातं दिवमपि सपत्राकृतममुं
त्रसन्तन्तेऽद्यापि त्यजति न मृगौ व्याधरभसः स्वलावण्याशंसा धृतधनुषमहन्नाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदैस्त्रीणं देवी यमनिरतदेहार्धघटना दवैति त्वामद्धा बत वरदमुग्धा युवतयः शमशानेष्वा स्मरहरपिशाचः सहचराश्चिताभस्मालेपः स्रगपीन्द्रकरोटिः परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविधमवधायातमरुतः प्ररेष्यः द्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदालोक्यालादं हृदयेव निमज्जामृतमये तदत्यन्तस्तत्त्वं किमपि यमिनस्तत किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहस्त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छन्नामेवं त्वयि परिणता बिभ्रतु गिरं न वेद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि तैं तिस्रो वृत्तिस्त्रिभुवनमथोत्रीनपि सुरा नकारद्रैर्वर्णैस्त्रिभिरभिदधत्तेन विकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वं शरणदघृणात्योमिति पदम् भवः शर्वो रुद्रः पशुपतिरथोग्रः सह महांस्तथा भीमेशाना वितीयदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रविहितनमस्योऽस्मि भवते नमो निदिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे
हराय नमो नमः। जनसुकृते सत्त्वौद्रिक्तौ मृडाय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। कृशपरिणतिचेतः क्लेशवश्यं क्वचेदं क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम्। असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनीपत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं न याति। असुरसुरमुनीन्द्रैरर्चितस्येन्द्रमौलिर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताविधानो रुचिरमलगुवृत्तैः स्तोत्रमेतच्चकार। अहरहरनवद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च। महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरो परं दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकाः क्रियाः महिम्नः स्तव पाठस्य कलां नार्हन्ति षोडशीम्। कुसुमदशन्नामा सर्वगन्धर्वराजः शिशुशशिधरमौलिर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकाशीद्दिव्यदिव्यं महिम्नः। सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नन्यचेताः व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम्। असमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारी शिवम् ईश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदा शिवः। त्वत्तत्त्वं न जानामि कीदृशोऽसि महेश्वरः यादृशोऽसि महादेव तादृशाय नमो नमः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तौ शिवलोके महीयते। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल विषहरेण हरप्रियेण
कण्ठस्थितेन पठितेन समाहितेन सुप्रीणीतो भवति भूतपतिर्महेशः। इति श्रीपुष्पदन्तविरचितं श्रीशिवमहिम्नः स्तोत्रं श्रीसाम्ब सदाशिवार्पणमस्तु। ॐ नमः शिवाय।